समर्पयामि। हरि ओं गणेशाय घटपतितपञ्चदेवताय नमः। ओं आवाहन संस्थापन ज्ञान नमो हृदय नमः शिरसे स्वाहासिकाय वज्र कवचाय हं नेत्रविसरणाभिसरकरतलकरपृष्ठाय अस्त्राय पटावधनवेणुगुणां हृदयकरण महामुद्रापणगण नमः। गणेशाय घटविजितपञ्चदेवताय नमः। स्तां स्त्रीं स्थिरभवः। ॐ नमः सर्वमङ्गलमाङ्गल्यवरणं नारायण सर्वकरुणकरते नारायणाय नमः। ॐ अविद्यार्थ सिद्ध्यार्थ उपजित दसुरासुरे विनाशाय नमः। पाणिहिरण्यगर्भे नमः। लक्ष्मीनारायणाय नमः। महेश्वराय नमः। सचिपुरन्दर्भे नमः। मातृपितृतरुणगणभ्यो नमः। ॐ कुलदेवताभ्यो नमः। इष्टदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। विद्यादिग्रह पूजितो पञ्चदेवताय।